अथ बुधकवचम्। अस्य श्रीबुधकवचस्तोत्रमहामन्त्रस्य कात्यायन ऋषिः अनुष्टुप् छन्दः। बुधो देवता यं बीजं क्लीं शक्तिः ॐ कीलकं मम बुधग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः भाम् अङ्गुष्ठाभ्यां नमः, भीं तर्जनीभ्यां नमः, भूं मध्यमाभ्यां नमः, वां अनामिकाभ्यां नमः, बौं कनिष्ठिकाभ्यां नमः, बह करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः वां हृदयाय नमः, भीं शिरसे स्वाहा, भूं शिखायै वषटे, वां कवचाय हुं, बौं नेत्रत्रयाय वौषटे, वः अस्त्राय फटे, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् बुधं पुस्तकहस्तं च कुङ्कुमस्य समद्युतिं, बुधं ज्ञानमयं सर्वं कुङ्कुमाभं चतुर्भुजं, खड्गशूलगदापाणिं वरमुद्राङ्कितं प्रभुं, पीताम्बरधरं देवं पीतमाल्यानुलेपनं, वज्राद्याभरणोपेतं किरीटमकुटोज्ज्वलं, श्वेतास्वरतमारोह्य मेरुं यान्तं प्रदक्षिणम्। अथ कवचम्। पीताम्बरधरः पातु पीतमाल्यानुलेपनः, बुधौ पातु शिरोदेशं, सौम्यः पातु च पालकं, नेत्रे ज्ञानमयः पातु, श्रुतिं पात्विन्दुनन्दनः, ग्रानं गदाधरः पातु, भुजौ पुस्तकभूषितः, मध्यं पातु सुराराध्यः, पातु नाभिं खगेश्वरः, कटिं कलात्मजः पातु, पातु चोरो सुरेश्वरः, जानुनीरोहिणी सूनुः, पातु जङ्गे फलप्रदः, पादौ बालासनः पातु, पातु सौम्योऽखिलं वपुः। फलश्रुतिः एतद्धि कवचं पुण्यं सर्वोपद्रवशान्तिदं, सर्वरोगप्रशमनं सर्वदुःखनिवारणम्, आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनम्। यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः, सर्वान् कामानवाप्नोति, दीर्घमायुश्च विन्दति। इति श्रीस्कान्दे महापुराणे बुधकवचं सम्पूर्णम्।